वर्गाः पृथ्वी पुरक्ष्माहृत् कथम् अमरकोशः नाम लिङ्गानुशासनम् एवम् अमरकोशः नाम लिङ्गानुशासनम् द्वितीयं काण्डम् अथ भूमिवर्गः वर्गाः पृथ्वी पुरक्ष्माहृत् वनौषधि मृगाजिभिः रुद्रह्मक्षत्रभिक्षूद्रैः साङ्गोपाङ्गैरिहोदिताः भूर्भूमिरचलानन्तारसा विश्वं भरा स्थिरा धरा धरित्री धरणिक्षोणिज्या काश्यपीक्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्राकः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गह्वरी धात्री गौरीला कुम्भिनी क्षमा भूतधात्री रत्नगर्भा जगती सागराम्बरा मृत्तिका प्रशस्ता तु मृत्सा च मृत्तिका उर्वरा सर्वसस्याध्या स्यादूषः क्षारमृत्तिका पुनरेकवारम् वर्गाः पृथ्वी पुरक्ष्माहृद्वनौषधि मृगाद्भिः निर्ब्रह्मक्षत्रविक्षूद्रैः साङ्गोपाङ्गैर्होदिताः भूर्भूमिरचयानन्ता रसा विश्वं परास्थिरा धरा धरित्री धरणिः क्षोणिज्या काश्यपीक्षितिः सर्वं सहा वसुमती वसुधोर्वी वसुन्धरा गोत्राकः पृथिवी पृथ्वी क्ष्मावनिर्मेदिनी मही विपुला गह्वरी धात्री गौला कुम्भिनी क्षमा भूतधात्री रत्नगर्भा जगती सागराम्बरा मृत्तिका प्रशस्ता तु मृत्सा च मृत्तिका उर्वरा सर्वसस्याढ्या स्यादूषः क्षारमृत्तिका अग्रे ऊषवानुषरोद्वावप्यन्यलिङ्गौ स्थलं स्थली ऊषवानुषरोद्वाप्यन्यलिङ्गौ एवं नास्ति ऊषवानुषरो द्वौ अपि ऊषवानुषरोद्वौ अपि अन्यलिङ्गौ स्थलं स्थली अन्यलिङ्गौ स्थलं स्थली अन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ समानौ मरुधन्वानौ द्वेखिला प्रहते समे वेखिला बृहते समे त्रिष्वथो जगति लोको त्रिष्वथो जगति लोको विष्टपं भुवनं जगत् इष्टपं भुवनं जगत् लोकोऽयं भारतं वर्षम् लोकोऽयं भारतं वर्षम् शरावत्यास्तु यो वधेः शरावत्यास्तु यो वधेः देशः प्राग्दक्षिणः प्राच्य देशः प्राग्दक्षिणः प्राच्य उदीच्यः पश्चिमोत्तरः उदीच्यः प्रत्यन्तो म्लेच्छदेशः प्रत्यन्तो मेच्छदेशः स्यात् मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिः आर्यावर्तः पुण्यभूमिः मध्यं विन्ध्यहिमालयोः मध्यं विन्ध्यहिमालयोः निवृज्जनपदो देशविषयौ निवृज्जनपदो देशविषयो तूपवर्तनम् रूपवर्तनम् त्रिष्वा गोष्ठान्नडप्राये त्रिष्वागोष्ठान्नडप्राये नड्वान्नड्वल इत्यपि नड्वान्नड्वल इत्यपि कुमुद्वान्
कुमुदप्राये कुमुद्वान् कुमुदप्राये कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे वेतस्वान् बहुवेतसे वेतस्वान् बहुवेतसे भवानेव वदति वा इदानीं? नवानुसरोद्वावपि अन्यलिङ्गौ स्थलं स्थली समानौ मरुधन्वानौ देहिला प्रहते समे त्रिष्वसो जगति लोको विष्ठपं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वधेः देशः प्राग्दक्षिणः प्राच्य उदीच्यः पश्चिमोत्तरः प्रत्यन्तो म्लेच्छदेशः स्यात् मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिः मध्यं विन्ध्यहिमालयोः निवृज्जनपदो देशः विषयो देशविषयौ निवर्जनपदो देशविषयो तूपवर्तनं त्रिष्वगोष्ठान्नडप्राये नड्वान् नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे पुनरेकवारम् ऊषवानुसरोद्वावपि अन्यलिङ्गौ स्थलं स्थले समानौ मरुधन्मानौ देहिला प्रहते समे त्रिष्वतो जगति लोको इष्टकं भुवनं जगत् लोकोऽयं भारतं वर्षं शरावत्यास्तु यो वदेः देशः प्राग्दक्षिणः प्राच्य उदीच्यः पश्चिमोत्तरः प्रत्यन्तो म्लेच्छदेशस्य मध्यदेशस्तु मध्यमः आर्यावर्तः पुण्यभूमिः मध्यं विन्ध्यहिमालयोः निवृज्जनपदो देशविषयो रूपवर्धनम् त्रिष्वगोष्ठानडप्राये नड्वान् नड्वल इत्यपि कुमुद्वान् कुमुदप्राये वेतस्वान् बहुवेतसे शान्तिमन्त्रं वदतु। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः अस्तु, सोमवासरे मिलिष्यामः।